ॐ नमो भगवते वासुदेवाय। अथ सप्तमोऽध्यायः। श्रीशुक उवाच। एवं ब्रुवाणं मैत्रेयं द्वैपायनसुतो बुधः प्रीणयन्निव भारत्य विदुरः प्रत्यभासत। विदुर उवाच। ब्रह्मन् कथं भगवतश्चिन्मात्रस्या विकारिणः लीलया चापि युज्येरन् निर्गुणस्य गुणाः क्रियाः। क्रीडायामुद्यमोर्भस्य कामश्चिक्रीडिशान्यतः स्वतस्तृप्तस्य च कथं निवृत्तस्य सदान्यतः। अस्त्राच्छिद्भगवान् विश्वं गुणमय्यात्ममायया तया संस्थापयत्येतद् भूयः प्रत्यपिधास्यते। देशतः कालतो योऽसा व्यवस्थातः स्वतोऽन्यतः अविलुप्तावबोधात्मा स युज्येता जया कथम्। भगवानेक एवैष सर्वक्षेत्रेष्वस्थितः अमुष्य दुर्भगत्वं वा क्लेशो वा कर्मभिः कुतः। एतस्मिन् मे मनो विद्वन् खिद्यते ज्ञानसङ्कटे तन्नः परानुद विभो कस्मलं मानसं महत्। श्रीशुक उवाच। स इत्थं चोदितः क्षत्रा तत्त्वजिज्ञासुना मुनिः प्रत्याह भगवच्चित्तः स्मयन्निव गतस्मयः। मैत्रेय उवाच। सेयं भगवतो माया यन्नयेन विरुध्यते ईश्वरस्य विमुक्तस्य कार्पण्यमुत बन्धनम् यदर्थेन विनामुष्य पुंस आत्मविपर्ययः प्रतीयत उपद्रष्टुः स्वशिरश्छेदनादिकः यथा जले चन्द्रमसः कम्पादिस्तत्कृतो गुणः दृश्यते सन्नपि द्रष्टुरात्मनो नात्मनो गुणः स वै निवृत्तिधर्मेण वासुदेवानुकम्पया भगवद्भक्तियोगेन तिरोधत्ते शनैरिह यदेन्द्रियोपरामोऽथ द्रष्ट्रात्मनि परे हरौ विलीयन्ते तदा क्लेशाः संसुप्तस्येव कृत्स्नसः अशेषसङ्क्लेशसमं विधत्ते गुणानुवादश्रवणं मुरारेः कुतः पुनस्तच्चरणारविन्द परागसेवारतिरात्मलब्धा। विदुर उवाच। सञ्छिन्नः संशयो मह्यं तव सूक्तासिना विभो उभयत्रापि भगवन् मनो मे सम्प्रधावते साध्वे तद्व्याहृतं विद्वन्नात्ममायायनं हरेः आभात्य पार्थं निर्मूलं विश्वमूलं न यद्बहिः यश्च मूढतमो लोके यश्च बुद्धेः परं गतः तावुभौ सुखमेधेते क्लिश्यत्यन्तरितो जनः अर्थाभावं विनिश्चित्य प्रतीतस्यापि नात्मनः तां चापि युष्मच्चरण सेवयाहं परानुदे यत्सेवया भगवतः कूटस्थस्य मधुद्विषः रतिरासो भवेत्तीव्रः पादयोर्व्यसनार्दनः दुरापाह्यल्पतपसः सेवा वैकुण्ठवर्त्मषु यत्रोपगीयते नित्यं देवदेवो जनार्दनः सृष्ट्वाग्रे महदादीनि सविकारान्यनुक्रमात् तेभ्यो विराजमुद्धृत्य तमनुप्राविशद्विभुः यमाहुराद्यं पुरुषं सहस्राङ्घ्रयोरुबाहुकम् यत्र विश्व इमे लोकाः सविकासं समासते यस्मिन् दशविधः प्राणः सेन्द्रियार्थेन्द्रियस्त्रिवृत्त्वयेरितो यतो वर्णास्तद्विभूतिर्वदस्वनः यत्र पुत्रैश्च पौत्रैश्च नप्तृभिः सह गोत्रजैः प्रजा विचित्राकृतया आसन् याभिरिदं ततं प्रजापतीनां सपतिश्चक्लृपेकान् प्रजापतीन् सर्गांश्चैवानुसर्गांश्च मनोन्मन्वन्तराधिपान्
एतेषामपि वंशांश्च वंशानुचरितानि च उपर्यधश्च ये लोका भूमिर्मित्रात्मजासते तेषां संस्थां प्रमाणं च भूर्लोकस्य च वर्णय तिर्यं मानुषदेवानां सरीसृपपतत्रिणां वदनः सर्गसंव्यूहं गार्भस्वेदद्विजोद्भिदां गुणावतारैर्विश्वस्य सर्गस्थित्यप्ययाश्रयं सृजतः श्रीनिवासस्य व्याचक्ष्वोदारविक्रमं वर्णाश्रमविभागांश्च रूपशीलस्वभावतः ऋषीणां जन्मकर्मादि वेदस्य च विकर्षणं यज्ञस्य च वितानानि योगस्य च पथः प्रभो नैष्कर्म्यस्य च सांख्यस्यं तन्त्रं वा भगवत् स्मृतं पाखण्डपथवैषम्यं प्रतिलोम निवेशनं जीवस्य गतयो याश्च यावतीर्गुणकर्मजाः धर्मार्थकाममोक्षाणां निमित्तान्यविरोधतः वार्ताया दण्डनीतेश्च श्रुतस्य च विधिं पृथक् श्राद्धस्य च विधिं ब्रह्मन् पितॄणां सर्गमेव च ग्रहनक्षत्रताराणां कालावयवसंस्थितिं दानस्य तपसो वापि यच्चेष्टापूर्तयोः फलं प्रवासस्थस्य यो धर्मो यश्च पुंस उतापदि येन वा भगवान् स्तुष्येद् धर्मयो निर्जनार्दनः सम्प्रसेदति वा येषा मे तदाख्याहि चानघ अनुव्रतानां शिष्यानां पुत्राणां च द्विजोत्तमा अनापृष्टमपि ब्रूयुर्गुरवो दीनवत्सलाः तत्त्वानां भगवंस्तेषां कतिधा प्रतिसङ्क्रमः तत्रेमं क उपासीरन् क उस्विदनुसेरते पुरुषस्य च संस्थानं स्वरूपं वा परस्य च ज्ञानं च नैगमं यत्तद् गुरुशिष्य प्रयोजनं निमित्तानि च तस्येह प्रोक्तान्यनघसूरिभिः स्वतो ज्ञानं कुतः पुंसां भक्तिर्वैराग्यमेव वा एतान्मे पृच्छतः प्रश्नान् हरेः कर्म विवित्सया ब्रूहि मे ज्ञस्य मित्रत्वा दजया नष्टचक्षुषः सर्वे वेदाश्च यज्ञाश्च तपोदानानि चानघ जीवाभयप्रदानस्य न कुर्वीरन् कलामपि श्रीशुक उवाच स इत्थमापृष्टपुराणकल्पः कुरुप्रधानेन मुनिप्रधानः प्रविद्धहर्षो भगवत्कथायां सञ्चोदितस्तं प्रहसन्निवाह ॐ जय जय श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां तृतीयस्कन्धे सप्तमोत्सवः श्रीकृष्णार्पणमस्तु।